नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिवारणं नानारत्नसमायुक्तकुण्डलादिविराजितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वाते न परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैः स्वशक्तितः व्रजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिवारणं नानारत्नसमायुक्तकुण्डलादिविराजितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वा